पद्मनाभस्तोत्रम्। विश्वं दृश्यमिदं यतः समयवद्यस्मिन्येतत् पुनः भासा यस्य विराजतेथ सकलं येनेह या निर्मितं यो वाचां मनसोऽप्य गोचरपदं मायातिगो भासते तस्मै देव नमोऽस्तु विश्वगुरवे श्रीपद्मनाभाय ते। लोके स्थावरजङ्गमात्मानि तु यः सर्वेषु जन्तुष्वलं चैतन्यात्मतया विशन् विलसति ज्ञानस्वरूपो मलः नो लिप्तः पयसेव पङ्कजदलं मायाश्रयस्तद्गुणैः तस्मै देव नमोऽस्तु विश्वगुरवे श्रीपद्मनाभाय ते। यस्य शस्य निषेवयानवमया त्वाचार्या वर्यानना दुद्भूतप्रतिमोपदेशविकसत्साद्धर्म नावाप्तया मिथ्यात्वं जगतः स्फुटं यदि भवेत्रजौ यथा हेस्तथा तस्मै देव नमोऽस्तु विश्वगुरवे श्रीपद्मनाभाय ते। रूपं यस्य मृगं च चेहं मनुजं नो कर्म जातिं च नो न द्रव्यं न गुणश्रियं न पुरुषं नैवासुरं नो सुरं नैवासच्च सदित्यनन्तदिशना प्राहुर्महान्तो बुधा तस्मै देव नमोऽस्तु विश्वगुरवे श्रीपद्मनाभाय ते। माताण्डोगगुणोदितस्तु तिमिरं यद्वत् पिनष्टिक्षणात् शीतं चानुपम्यता च हुतुभागरोगान्यतैवौषधम् अज्ञानं किल तत्त्वदेव कृपया तोऽसौ विदत्ते हतं तस्मै देव नमोऽस्तु विश्वगुरवे श्रीपद्मनाभाय ते। कल्पान्ते तु चराचरेत भुवने नष्टे समस्ते पुनः गम्भीरेण तथा मितेन तमसा व्याप्ते च दिग्मण्डले योऽसौ भाति तथा विभुर्भवति मिस्से च स्वरूपो निशं तस्मै देव नमोऽस्तु विश्वगुरवे श्रीपद्मनाभाय ते। लोके छात्र समाधिषट् कविक सिद्ध्य प्रबोधोज्ज्वल स्वान्ताः शान्ततमा जितेन्द्रियगणा धन्यास्तु सन्न्यासिनः मुक्तिं यत्करुणालवेन सरसं सम्प्राप्नुवन्ति हते तस्मै देव नमोऽस्तु विश्वगुरवे श्रीपद्मनाभाय ते। कृत्वा हन्तमकान्यथा विधिपुमान् स्वर्गैच्छया भूतले तेषां तत्र फलं च पुण्यसदृशं भुक्ते च नाथोऽधिकं सेवा यस्य ददाति मुक्तिममलाम् आनन्दसान्द्रां स्थिरं तस्मै देव नमोऽस्तु विश्वगुरवे श्रीपद्मनाभाय ते। स्वेनैवेह विनिर्मितं खलु जगत्कृत्स्नं स्वतो लीलया स्वेनेदं परिपालितं मुनेः स्वेनैव सन्नाशितं पश्यान्तो मुदितः प्रभुवे विलसति श्रेयोजनं सात्वतां तस्मै देव नमोऽस्तु विश्वगुरवे श्रीपद्मनाभाय ते। चित्ते यस्य तु यादृशी प्रभवति श्रद्धा निजाराधने त्वद्वत्परिपालनाय विहितश्रद्धाय विश्वात्मने सच्चित्पूर्णसुखैकवारिधि लसत्कल्लोलरूपाय वै तस्मै देव नमोऽस्तु विश्वगुरवे श्रीपद्मनाभाय ते। जयतु सोऽयं पद्मनाभो मुकुन्दो निजचरणरतनां पालने बद्धदीक्षः अविकलमपि चायो श्रीसुखारोग्यकीर्तिः प्रतिदिनमपि पुष्टन् स्वानुकम्पासुधाभिः एवं जगत्त्रयगुरो कमला परस्य सङ्कीर्तनं गुणगणाब्धिलवस्य किञ्चित् देवस्य तस्य कृपयैव कृतं मयेदं सन्तो गुणन्तु रसिकाः किल सप्रमोदम्।